ॐ ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो नमो नमः। मम आत्मबन्धवः सर्वेषां कृते भगवतः आशीः। अद्य वयं संस्कृतभाषायां कानिचन अंशानि वेदविषये भवन्तः श्रोतुं श्रद्धा आसक्तिं प्रदर्शितवन्तः। अहं वेदविषये किञ्चित् वक्तुम् इच्छामि, वक्तुकामः। भवन्तः सर्वे श्रद्धया शृण्वन्तु, एकाग्रचित्तया चित्तेन शृण्वन्तु इति मम आकाङ्क्षा अस्ति। अस्तु, अस्माकम् अद्यतनविषयः वेदः चक्षुः सनातनम्। वयं सर्वे जानीमः सनातनम् इति किमस्ति। सनातनं परमेश्वरस्य नाम। यः सदा भवति, यः सदा भवति, सदैव भवति, सर्वदा भवति, तदेव सनातनम्। जीर्णं न भवति, शीर्णं न भवति, वृद्धाप्यं न अवगच्छति, गच्छति, न प्राप्नोति, तस्य नाम सनातनमिति। सदा भवति, सदा उन्नतस्थितौ नवीनतमं नूतनं भवति, तदेव सनातनम्। अस्तु, सनातनं परमात्मनः नाम अस्ति। ईश्वरस्य नाम सनातनं। तं वयं सर्वे ज्ञातुम् इच्छामः। भगवन्तं परमेश्वरम् ईश्वरं प्रत्यक्षं कर्तुम् इच्छामः। ईश्वरस्य साक्षात्कारार्थं वयं सर्वे प्रतिदिनं प्रयत्नं कुर्मः। ईश्वरः अस्माकं हृदये अस्ति, हृदिस्थाने अस्ति। तत्र वयं प्रतिनित्यं यदि ध्यायामः, ध्यानं कुर्मः, उपासनां कुर्मः चेत् तदा ईश्वरस्य दर्शनं भवति। ईश्वर दर्शनमात्रेण अस्माकम् इत्युक्ते आत्मनः यत् चरमलक्ष्यमस्ति तत् प्राप्य आत्मा संतृप्तिर्भवति। अतः वयं सर्वे सनातनस्य दर्शनार्थं चक्षुः आवश्यकी अस्ति। अतः वेदः चक्षुः सनातनं। चक्षुः इत्युक्ते दर्शनस्य साधनं। दर्शनसाधनं चक्षुः अस्ति। वयं सर्वे संसारे स्मः, प्रपञ्चे स्मः। संसारे यानि पदार्थानि सन्ति तानि पदार्थानि वयं द्रष्टुम् इच्छामः। दर्शनं कथं भवति? नेत्रेण, चक्षुषा दर्शनं भवति। यदि नयनं नेत्रं न भवति चेत् वयं किमपि पदार्थं द्रष्टुं न शक्नुमः। संसारे बहूनि पदार्थानि सन्ति, बहूनि वस्तूनि सन्ति, बहूनि पुस्तकानि सन्ति।
दृश्य पदार्थानि बहूनि सन्ति, तानि सर्वाणि वयं सर्वे नेत्राभ्यां नयनाभ्यां चक्षुषा एव द्रष्टुं शक्नुमः। अतः नेत्रम् आवश्यकमेव अस्ति। अतः केचन जनाः वदन्ति नयनं प्रधानं, सर्वेन्द्रियाणां नयनं प्रधानं। यानि इन्द्रियाणि सन्ति सर्वेन्द्रियाणां किमस्ति? नयनमेव अस्ति। यतोहि नयनेन एव नयनेन एव वयं सर्वं ज्ञातुं शक्नुमः। अतः सर्वेन्द्रियाणां नयनं प्रधानम् इति वदन्ति सर्वे। अतः वयं यथा अस्माकं शरीरे, अस्माकं मानव शरीरे एषः शरीरः, एषः देहः जन्म 84 लक्षाणि यानि जन्मानि सन्ति तेषु सर्वेषु सर्वश्रेष्ठ जन्म मानव जन्म अस्ति इति वयं सर्वे जानीमः। अस्य शरीरस्य प्रधान इन्द्रियं नयनम् अस्ति। नयनेन वयं सर्वे सर्वं द्रष्टुं शक्नुमः इति जानीमः। एवमेव सनातनम् इत्युक्ते ईश्वरस्य दर्शनं। संसारे यानि पदार्थानि सन्ति तानि पदार्थानि वयं संपूर्णतया यदि वयं ज्ञातुम् इच्छामः चेत् केन ज्ञानेन, केन पुस्तकेन, केन माध्यमेन वयं ज्ञातुं शक्नुमः? केवलं ज्ञानेनैव। तदेव वेदम्। अतः वेदः चक्षुः सनातनम्। वेदः चक्षुः सनातनम्। वेदः सनातनम् अस्ति। वेदः ईश्वरस्य ज्ञानम् अस्ति। ईश्वरं प्राप्तुं यदि यः कोऽपि इच्छति चेत्, ईश्वरस्य दर्शनार्थं यः प्रयत्नं कर्तुम् इच्छति चेत् तस्य माध्यमं प्रक्रिया अस्ति वेद प्रक्रिया। यः वेदं पठति, वेद आज्ञा अनुसारेण यः स्वस्य आचरणं सम्यक् कुर्वन्ति, ईश्वरस्य अनुशासनम्, ईश्वरस्य आज्ञां किमस्ति यदि वयं ज्ञातुम् इच्छामः चेत् वेदः एकः एव साधनः अस्ति। अतः वेद परम प्रमाणम् अस्ति। अतः वयं सर्वे वेदे यानि मन्त्राणि सन्ति, वेद स्वाध्यायार्थं, वेद पठनार्थं, वेद अध्ययनार्थं वयं सर्वे प्रयत्नपूर्वकेन पुरुषार्थं कुर्मः चेत् सम्यक् भवति। अस्माकं जीवनलक्ष्यमेव वेदस्य पठनपाठनमेव। अस्माकं पूर्वजाः ये ऋषयः आसन्, ये योगिजनाः आसन्, ये ज्ञानिजनाः आसन्, अस्माकं महापुरुषाः, अस्माकं महाराजा जनाः, सम्राजः सर्वे अपि संस्कृतं वदन्ति स्म, वेदं पठन्ति स्म। पूर्वकाले अध्ययन अध्यापनस्य प्रक्रिया एव वेदमेव, शास्त्राध्ययनम् इति वदन्ति। अतः अधुना अपि आधुनिककालेपि यः वैज्ञानिकः, यः अध्येता, विद्यार्थी सर्वाणि पदार्थानि सम्यक् रूपेण अवगन्तुम् इच्छति चेत् सः अवश्यरूपेण वेदस्वाध्यायं पठनीयम्
यदि पठति अध्ययनं करोति चेत् तस्य ज्ञानं परिवर्धते। संसारे पृथ्वीतः परमेश्वरपर्यन्तं सर्वाणि पदार्थानि वास्तवज्ञानं सत्यज्ञानं वेदेषु एव अस्ति। अतः महर्षि दयानंद सरस्वती महोदय अपि आर्यसमाजस्य 10 नियमानि यानि सन्ति तेषु नियमेषु प्रथमनियमम् अस्ति। तस्य मूलं सारांशम् एवमेव अस्ति। आदिमूलः परमेश्वरः अस्ति। परमेश्वरस्यार्थं सत्यज्ञानम् आवश्यकम् अस्ति। सत्यज्ञानं वेदः एव अस्ति। अतः यः वेदं पठति, वेदस्य अध्ययनं करोति, प्रयत्नपूर्वकेन करोति, अभ्यासं करोति चेत् वेदरूप चक्षुषा वेदरूप नेत्रेण सनातनं द्रष्टुं शक्नोति। इत्युक्ते परमेश्वर दर्शनार्थं परमेश्वरस्य दर्शनं भवति। यः वेदं पठति, यः संस्कृतं पठति, यः प्रतिनित्यं वेदस्वाध्यायं करोति, सः एव तस्य पदार्थस्य संपूर्ण ज्ञानम् अवगन्तुं शक्नोति। अतः अहम् अद्य वेदः चक्षुः सनातनमिति एष पाठ्यांशः अहं स्वीकृतः। अतः वयं प्रतिनित्यं ऋषयः अपि शास्त्रे उक्तवन्तः सर्वं परित्यजतु किन्तु वेदं मा परित्यजतु। नास्तिको वेदनिन्दकः। यः ब्राह्मणः क्षत्रियः वैश्यः वेदं न पठति, वेदस्य स्वाध्यायं न करोति प्रतिदिनं, यः वेदं परित्यज्य अन्यत्र प्रयत्नं करोति चेत्, यः वेदं परित्यज्य अन्यत्र परिश्रमं करोति चेत् सः वेदनिन्दकः अस्ति। तस्य परिज्ञानं तस्य ज्ञानं न परिवर्धते। हृदे ज्ञानान् मुक्तिः। ज्ञानात् मुक्तिः वयं सर्वे इतः पूर्वं सूत्रं पठितवन्तः। ज्ञानान् मुक्तिः। मुक्ति कथं भवति? ज्ञानात् एव मुक्तिर्भवति। ज्ञानं किं भवति? वेदमेव एकमेव सत्यज्ञानम् अस्ति। अतः वेदं स्वप्रमाणं वेदः एव परमेश्वरस्य स्वतः प्रमाणम् अस्ति। अतः वयं सर्वे यत्र कुत्रापि येषु अंशेषु श्रवणेषु किमपि सन्देहं भवति चेत् तदा अस्य प्रश्नस्य सन्देहस्य निवृत्ति केवलं तस्य प्रमाणं वेदः एव भवति। अतः प्रतिनित्यं स्वाध्यायान् मा प्रमदः। तत्र गुरुः वदति, गुरुकुले यः ब्रह्मचारी विद्यार्जनं संपूर्णं कृत्वा बहिर्गन्तुम् इच्छति, बहिर्गत्वा गृहस्थाश्रमे गन्तुम् इच्छति, तं ब्रह्मचारिणं गुरुः वदति, भवान् सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः, स्वाध्यायान् मा प्रमदितव्यम्। एवं सः गुरुः उपदेशं करोति। तत्र स्वाध्याय इत्युक्ते किं भवति? स्वाध्याय इत्युक्ते केवलम् एकमेव शास्त्रमस्ति, तदेव वेदम्। अथवा वेदं पठित्वा यः ऋषिः, ये ऋषयः शास्त्रं निर्मितवन्तः, तं शास्त्रमपि आप्तप्रमाणं भवति। शास्त्रं पठितुं स्वाध्यायं भवति कर्तुं शक्नोति। अतः वेदशास्त्राध्ययनम् अवश्यमेव प्रतिनित्यं करणीयमस्ति इति अस्माकं पूर्वजाः ऋषयः उक्तवन्तः। अतः वयं प्रतिनित्यं वेदस्वाध्यायम् अवश्यरूपेण करणीयमस्ति। वेदे
बहूनि मन्त्राणि सन्ति, 20,000 अधिकमन्त्राणि सन्ति चतुर्षु वेदेषु। प्रथमवेदः ऋग्वेदः अस्ति, द्वितीयवेदः यजुर्वेदः, तृतीयवेदः सामवेदः, चतुर्थवेदः अथर्ववेदः अस्ति। ऋग्वेदः ज्ञानकाण्डम् अस्ति ऋग्वेदे, यजुर्वेदे कर्मकाण्ड अस्ति, कर्मविषये बहूनि विषयानि तत्र सन्ति, सामवेदे उपासनविषयानि सन्ति, अथर्ववेदे व्यवहारविषयानि, विज्ञानविषयानि, आयुर्वेदविषयानि तत्र सन्ति। अतः चतुर्षु वेदेषु सम्पूर्णज्ञानमस्ति। तदर्थं वयं प्रतिनित्यम् एकस्य मन्त्रस्य पठनं कृत्वा, मन्त्रस्य जपं कृत्वा, मन्त्रस्य अभ्यासं कृत्वा, स्मरणं कृत्वा, तस्य भावमपि अर्थमपि यदि वयम् अवगन्तुम् इच्छामः, अवगन्तुम् अभ्यासं कुर्मः चेत् सम्यक् भवति। प्रतिनित्यम् एकस्य मन्त्रस्य स्वाध्यायम् अवश्यरूपेण करणीयमस्ति सर्वैः मानवैः। यः मानवः एवं प्रयत्नं करोति चेत् सः स्वस्य जीवनं सार्थकं करोति। यतोहि अस्य मानवजन्मनः अन्तिमचरमलक्ष्यं, परमलक्ष्यम्, अन्तिमगम्यं किमस्ति? ईश्वर प्राप्ति, ईश्वर साक्षात्कारम्। अतः ईश्वर साक्षात्कारं वेद स्वाध्यायेन एव भवति, नो चेत् न भवति। यः संस्कृतं जानाति, यः वेदं पठति, वेदे यत्किमपि ज्ञानमस्ति तत् ज्ञानं सम्पूर्णतया अवगन्तुं शक्नोति चेत् तदा स्पष्टतया, सरलतया सर्वेषां पदार्थानां ज्ञानं भवति। तस्य पदार्थस्य उपयोगं कथं करणीयमपि सः जानाति। सम्यक्तया सः तस्य उपयोगं करोति स्म। तदा सः इहलोके परलोके सुखम् अनुभवति, तस्य जीवनं सफलं भवति। अतः एषा विद्या केवलं वेदे एव अस्ति, अन्यत्र नास्ति। अस्माकं विद्यालये, आधुनिकविद्यालये नास्ति, प्रवृत्तिमार्गम् अस्ति। आधुनिकविद्यालये प्रवृत्तिमार्गं, धनार्जनमार्गं, धनार्जनं तदर्थं वृत्तिविद्या अस्ति, किन्तु प्रवृत्तिविद्या, निवृत्तिविद्या केवलं वेदे एव अस्ति। तेन स्वजीवनं सफलं कर्तुम् इच्छति, संस्काररूपेण सफलं कर्तुम् इच्छति केवलं वेद स्वाध्यायेन एव। अतः वेदः चक्षुः सनातनं, वेदः चक्षुः एव भवति। अस्माकं शरीरे प्रधान इन्द्रियं नयनमस्ति, प्रधानं भवति, नयतीति नयनम् अस्माकं शरीरम्, अस्माकं मार्गं सुगमं करोति। दर्शनमात्रेण एव सर्वाणि पदार्थानि अवश्यरूपेण वयं सर्वे अवगन्तुं शक्नुमः। तं ज्ञात्वा वयं विना कमपि पृष्ट्वा वयं गच्छामः। एवमेव वेदस्वाध्यायेन वेदः ज्ञानचक्षुः अस्ति। वयं सर्वे जानीमः, शिवस्य पौराणिकरूपेण, अलङ्कारिकरूपेण त्रिनेत्रधारी अस्ति शिवः शङ्करः। तस्य मध्ये, भ्रिकुटिमध्ये यत्र तिलकं धारयति तत्र ज्ञानचक्षुः अस्ति, ज्ञाननेत्रमस्ति इति वयं सर्वे दृष्टवन्तः, पश्यामः। धारावाहिकायां तत्र यत्र कुत्र चित्रे अपि, दूरदर्शने अपि वयं सर्वे, चलनचित्रे अपि वयं सर्वे पश्यामः। एवम् एषः अलङ्कारिकविषयः अस्ति। यः वेदं पठोति तस्य ज्ञाननेत्रम् उद्घाटनं भवति, तस्य ज्ञाननेत्रं भवति। यः वेदं पठति तस्यैव भवति। यः वेदं न पठति तस्य ज्ञाननेत्रं न भवति। ज्ञाननेत्रेणैव, वेदनेत्रेण, ज्ञाननेत्रेण एव वयम् ईश्वरस्य, शिवस्य दर्शनं कर्तुं शक्नुमः। अतः प्रयत्नपूर्वकेन वेदे यानि मन्त्राणि सन्ति,
अग्निमीळे पुरोहितं यज्ञस्य देवं ऋत्विजं होतारं रत्नधातमं। ऋग्वेदस्य प्रथममन्त्रः अस्ति एषः। अग्निम् ईळे पुरोहितम्। एषः ईश्वरः अग्निस्वरूपः प्रकाशस्वरूपः अस्ति। अग्निम् ईळे इत्युक्ते स्तुति। वयं सर्वे स्तुतिं कुर्मः, वयं सर्वे तस्य उपासनां कुर्मः, प्रार्थयामः, प्रशंसार्थं वयं सर्वे ध्यानं कुर्मः। अतः ईश्वरः अग्निस्वरूपः, ज्ञानस्वरूपः, प्रकाशस्वरूपः परमेश्वरः अस्ति। अग्निं तम् ईश्वरम् ईळे अहम् उपासनां करोमि, ध्यानं करोमि, स्तुतिं करोमि। पुरोहितः सः ईश्वरः कथमस्ति? पुरोहितः अस्ति। अस्मिन् संसारे विश्वे यानि पदार्थानि सन्ति, ये प्राणयाः सन्ति, तान् सर्वान् सः ईश्वरः हितपूर्वकेन हितदृष्ट्या सर्वान् रक्षयति। अतः पुरस्य हितं करोति। पुरः अत्र इत्युक्ते ब्रह्माण्डः, ब्रह्माण्डस्य हितं करोति परमेश्वरः। अतः सः पुरोहितः अस्ति, सृष्टियज्ञं करोति। सृष्टियज्ञस्य पुरोहितः परमेश्वरः एव अस्ति। अतः पुरोहितम् अग्निं पुरोहितं द्वितीया विभक्ति एकवचनम् अस्ति तत्र। पुरोहितं देवस्य अग्निमीळे पुरोहितं यज्ञस्य देवम् अस्य सृष्टियज्ञः, अस्य यज्ञस्य देवः परमेश्वरः अस्ति। तं परमेश्वरं वयं सर्वे ईळे स्तुतिं कुर्मः। अग्निम् ईळे एवमेव पुरोहितम् ईळे, यज्ञस्य देवम् ईळे, ऋत्विजम् अस्य यज्ञस्य ऋत्विजः यः यज्ञं समापयति, यज्ञस्य निर्वहणं करोति, कारयति, सम्यक् रूपेण कारयति, तस्य नाम ऋत्विजः। ऋतुकालानुसारेण सामग्रीम् एकत्रितं कृत्वा एवं कारयति, यज्ञं कारयति। सर्वेषां कृते परमेश्वरः सत्वरजस्तमस्य प्रकृतिमूलतत्त्वानि समीकृत्य सः सृष्टियज्ञं करोति। अतः अस्य यज्ञस्य ऋत्विजः ऋत्विक् परमेश्वरः अस्ति। तं ऋत्विजम् ईळे अहं स्तुतिं करोमि। एवं प्रथम पंक्ति अस्मिन् यत् पदं शब्दः अस्ति, अहम् अग्निम् ईळे, अहं पुरोहितम् ईळे, अहं यज्ञस्य देवम् ईळे, अहं ऋत्विजम् ईळे, एवं वाक्यनिर्माणं भवति। एवमेव होतारं रत्नधातमम् अस्य यज्ञस्य सृष्टियज्ञस्य सृष्टिनिर्माणं करोति। अस्य होता शक्ति प्रदाता कोऽस्ति? ईश्वरः एव अस्ति। होता इत्युक्ते लौकिक व्यवहारे लौकिके कः होता भवति? यः यजमानः यजमानी भवति। यजमानी किं करोति? घृतं सामग्रीं समर्पयति यज्ञकुण्डे। एवमेव एषः ईश्वरः परमेश्वरः ओम स्वरूपः सच्चिदानंद स्वरूप परमेश्वरः किं करोति? होतारं भवति। अत्र सर्वाणि स्वशक्ति स्वरूप क्रियाणि ज्ञानं पदार्थानि समीकृत्य एवमेव शक्तिं प्रददाति सर्वेषां कृते। अतः अस्य यज्ञस्य ब्रह्माण्डस्य होता अस्ति परमेश्वरः। तं परमेश्वरं होतारम् अहम् ईळे। रत्नधातमम् अस्ति, सर्वाणि लोकानि धारयति, सर्वाणि पदार्थानि धारयति, सर्वाणि रत्नानि धारयति। यः धारयति स एव रत्नधाता अस्ति। रत्नधातमं परमेश्वरम् अहम् ईळे। एवं अस्य मंत्रस्य अर्थं भवति, हे परमेश्वर, ओम इत्युक्ते हे परमेश्वर, अहम् अग्निम् ईळे, पुरोहितम् ईळे, यज्ञस्य देवम् ईळे, ऋत्विजम् ईळे, होतारम् ईळे, रत्नधातमम् ईळे, सर्वमपि भवान् एव अस्ति। अतः भवतः विशेषणानि सन्ति। एतानि सर्वाणि भवन्तम् अहं प्रतिनित्यं स्तुतिं करोमि। ईळे इळ स्तुतौ धातुपाठे अस्य अर्थं कृतवान् पाणिनि महोदयः। ईड स्तुतौ स्तुति इत्युक्ते वयं सर्वे जानीमः प्रशंसां। गुणान् स्मृत्वा तस्य
परमेश्वरस्य प्रशंसां कुर्मः। यदि वयं प्रशंसां कुर्मः चेत् अस्माकं मनसि भक्ति परिवर्धते, श्रद्धा उत्पन्ना भवति, परिवर्धते, आसक्ति अपि परिवर्धते। वयं लौकिक व्यवहारे अपि यस्य वयं सर्वे भक्ताः भवामः, शिष्याः भवामः, अनुयायिनः भवामः, तदा तस्य गुणस्य वर्णनं कुर्मः, प्रशंसां कुर्मः। तस्य वयं सर्वे अभिमानिनः भवन्ति। अभिमान इत्युक्ते तेलुगु भाषायां भवति, तस्य प्रशंसकाः भवामः। अतः स्तुतिं कुर्मः। परमेश्वरस्य प्रतिक्षणं प्रति व्यवहारे क्रिये यदि वयं तस्य ईश्वरस्य स्मरणं कुर्मः चेत् भवतः ज्ञानेनैव, भवतः शक्तिपातेनैव भवान् सर्वेषां कृते ज्ञानं प्रदत्तवान्, शक्तिं प्रदत्तवान्, शरीरं प्रदत्तवान्। अतः भवान् अस्माकं परमसहायकः अस्ति, भवान् अस्माकं परम दयालु अस्ति, कृपालु अस्ति, मातापिता अस्ति, शाश्वत मातापिता अस्ति। अतः वयं सर्वे प्रतिनित्यं भवन्तम् ईडे, अहम् ईडे, प्रतिनित्यम् अहम् ईडे, अहं स्तुतिं करोमि, भवतः स्तुतिं करोमि। अस्य मन्त्रस्य अर्थमस्ति। एवं यदि वयम् ओम अग्निमीळे पुरोहितं यज्ञस्य देवं ऋत्विजं होतारं रत्नधातु अर्थं कुर्मः चेत् सम्यक् भवति। एवं भवन्तः सर्वे प्रयत्नं कुर्वन्तु। संस्कृतमाध्यमेनैव वेदस्वाध्यायं करणीयम् अवश्यरूपेण। अस्माकम् आत्मभाषा, अस्माकं परमात्मभाषा, स्वच्छभाषा, पवित्रभाषा का अस्ति यदि वयं पश्यामः चेत् संस्कृत अस्माकं भाषा, सहज भाषा, स्वाभाविकी भाषा अस्ति। अतः वयं सर्वे प्रतिनित्यम् अभ्यासं कुर्मः। वयं सर्वे अभ्यासं कुर्मः चेत् अस्माकं जन्म सफलं भवति। अतः अहं प्रयत्नं करोमि, भवन्तः सर्वे अपि प्रयत्नं कुर्वन्तु। प्रतिनित्यं स्वाध्यायं कुर्वन्तु, वेदस्य स्वाध्यायं कुर्वन्तु। वेदमन्त्रं पठित्वा तस्य मन्त्रस्य अपि भावं संस्कृतभाषायामेव अभ्यासं कुर्वन्तु। एवं आत्मनि आगच्छेत्, भावयुक्त मंत्राभ्यासं सम्यक् भवति। अतः भवन्तः सर्वे गायत्री मंत्रस्य, विश्वानि देव मंत्रस्य, मृत्युंजय महामंत्रस्य अभ्यासं प्रतिनित्यं करणीयमस्ति। सर्वेषां कृते सम्यक् भवति। अतः अस्य अद्यतन यः पाठ्यांशः अस्ति, वेदः चक्षुः सनातनम्। अतः सनातनस्य परमेश्वरस्य दर्शनार्थं वेदः एव चक्षु भवति, नयनं भवति, सर्वेन्द्रियाणां नयनं प्रधानम्। एवमेव सर्वज्ञानानां प्रमाणं, प्रथम साधनं, परम साधनं वेदः एव अस्ति। अतः सर्वैः प्रयत्नं करणीयमस्ति इति मत्वा अहम् अद्य वेदः चक्षु सनातनमिति कालांशं पाठ्यांशं स्वीकृत्य अहं मम स्वशक्ति अनुसारेण संस्कृतभाषायां प्रवचनं कृतवान्, स्वभावान् प्रकटीकृतवान्। भवन्तः सर्वे, अहम् आशासे भवन्तः सर्वे अवगतवन्तः इति अहं मन्ये। भवन्तः अपि एवमेव प्रयत्नं कुर्वन्तु। प्रतिनित्यं संस्कृत संभाषणार्थं
సంస్కృత భాషాయాం యాని పుస్తకాని సంతి తాని పుస్తకాని కథారూపక పుస్తకాని అథవా శ్లోకరూపేణ ఏవమేవ ప్రయత్నం కుర్వంతు. బంధువులారా, ఇంతవరకు ఏదైతే మీకు వేద చక్షు సనాతనం అనేటువంటి విషయం గురించి మీకు చెప్పడం జరిగిందో, సంస్కృత భాషలో మీకు అది అర్థం కావాలి, కొంత అభ్యాసం కావాలనే ఉద్దేశంతో చెప్పడం జరిగింది. నిజంగా ఏదైతే ఇది సూక్తి ఉందో, వాక్యం ఉందో, వేద చక్షు సనాతనం అనేది ఇది నిజము. ఈరోజు ప్రపంచంలో మన దేశంలో ముఖ్యంగా సనాతనం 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 అని అందరూ అంటూ ఉన్నారు. సనాతన సంస్కృతిని, సనాతనాన్ని, సనాతన ధర్మము అని అంటున్నారు. కానీ నిజంగా సనాతనం అంటే ఏమిటియో తెలియనటువంటి వారు చాలా మంది ఉన్నారు. అది వారి అమాయకత్వము. అటువంటి అమాయకత్వాన్ని దూరం చేయడానికి, వారిలో ఉన్నటువంటి అజ్ఞానాన్ని దూరం చేయడానికి మనం అందరం ప్రయత్నం చేయాలి. మనం మనలో ఉన్న అజ్ఞానాన్ని దూరం చేసుకుంటూ ఎదుటి వ్యక్తిలో ఉన్నటువంటి అజ్ఞానాన్ని దూరం చేయడానికి ప్రేమపూర్వకంగా ప్రయత్నం చేయాలి. మహర్షి దయానంద సరస్వతి గారు అదే ప్రయత్నం చేశారు. ఏదైతే వారి జీవితంలో ఏ జ్ఞానాన్ని, ఏదైతే పరమేశ్వరుని యొక్క అనుభూతిని వారు పొందినారో, ఆ అనుభూతిని, ఆ జ్ఞానాన్ని 10 మందికి పంచినట్టయితే తను ఏ విధంగా అయితే లాభపడుతూ సంతోషంగా మానవ జన్మను సఫలం చేసుకుంటూ ఉన్నారో, అటువంటి ముఖ్యమైనటువంటి పరమ సాధనమైనటువంటి వేదాన్ని అందరికీ అందించాలి అనేటువంటి భావనతోని వారు తమ శక్తి అనుసారం, శక్తికి మించి కూడా మహర్షి దయానంద సరస్వతి గారు ప్రయత్నం చేసినారు. దాని కొరకు సర్వస్వం అర్పించినారు. మరి మనమందరం కూడా మనలో ఉన్నటువంటి అజ్ఞానాన్ని ఈరోజు తెలియకుండా, తెలియనితనంతో, అనుమానాలతో, సందేహాలతో, భ్రాంతులతో పరస్పరంగా మతాల వారు గాని, కులాల వారు గాని, సాంప్రదాయాల వారిని, రకరకాల వ్యక్తులు గాని అభిప్రాయ భేదాలతో గొడవపడుతున్నారు, కొట్లాడుకుంటున్నారు, అశాంతికి గురి అవుతున్నారు. మరి వీటన్నిటికీ సమాధానము ఏది అంటే అది కేవలం వేదం ఒకటే. అందుకే వేద చక్షు సనాతనం అన్నారు. సనాతనం అర్థం కావాలి అంటే వేద స్వాధ్యాయం ఏదైతే ఋషులు, మహర్షులు పద్ధతిలో రచన చేశారో, వారి భాష్యాన్ని మనకు అందించినారో ఋషులు, మహర్షులు, ఆ పద్ధతిలో మనం వేద స్వాధ్యాయం చేసినట్లయితే సనాతనం అనేటువంటి దానికి అర్థమవుతుంది. ఎందుకంటే ప్రపంచంలో ఉన్నటువంటి పదాలు, ముఖ్యంగా ఆధ్యాత్మిక రంగంలో, క్షేత్రంలో ఉన్నటువంటి పదాలన్నీ కూడా అది సంస్కృత భాషకు 100% సంస్కృత భాషకు సంబంధించింది. కాబట్టి ఎవరైతే సంస్కృత వ్యాకరణం తెలిసి ఉంటారో, సంస్కృతం నేర్చుకుని ఉంటారో, వారికి మాత్రమే ఆ పదం యొక్క సంపూర్ణ అర్థం తెలుస్తుంది. కాబట్టి సనాతనము అంటే ఏదో మనం మూర్తి పూజ చేయడము, విగ్రహారాధన చేయడము, జై శ్రీరామ్ అనడము, లేదా ఇంకా ఏదో మనం ఈరోజు ప్రపంచంలో, మన దేశంలో జరుగుతున్నటువంటి ఏవైతే ఘట్టాలు ఉన్నాయో అంత మాత్రాన అది సనాతనం అనబడడానికి వీల్లేదు. దానికి ఎంతో శ్రమించాల్సి ఉంటుంది, తెలుసుకోవాల్సి ఉంటుంది. అలా సనాతన సంస్కృతి యొక్క మూలము పరమేశ్వర ప్రాప్తి. ఆ పరమేశ్వర ప్రాప్తికి సంబంధించినటువంటి సమస్త జ్ఞానము, సమస్త ప్రక్రియ, ఏదైతే యోగ ప్రక్రియ, యోగ సాధన ప్రక్రియ ఉందో, ఆ యోగ సాధన ప్రక్రియలో ఎవరైతే వెళ్తుంటారో, శాస్త్రాధ్యయనం చేస్తుంటారో, ఆ విధంగా నడుస్తుంటారో, ఆచరిస్తుంటారో, ఆ విధంగా వ్యవహారంలో తమ జీవితాన్ని ఆ విధంగా అన్వయించుకుంటారో, అటువంటి వారి సనాతనాన్ని అర్థం చేసుకోగలుగుతారు. అటువంటి వారు మాత్రమే సనాతనాన్ని దర్శనం చేసుకోగలుగుతారు. అది కేవలం వేద చక్షు సనాతనం. కాబట్టి దీనికి మించినటువంటి ఇంకొక పద్ధతి లేనే లేదు. ఇదే అంతిమ మార్గం, ఇదే ప్రథమ మార్గం, ఇదే శాశ్వతమైనటువంటి మార్గం. ఇది తప్ప ఇంకొక మార్గము లేనే లేదు. అందుకలకే నాణ్య పంథ విద్యతే అయనాయ, ఈ మార్గం తప్ప ఇంకొక మార్గం లేనే లేదు అని మనకు వేదమే స్పష్టం చేస్తుంది. మరి మనమందరం కూడా తప్పకుండా ప్రయత్నం చేద్దాం. ప్రయత్నం చేసి మరి వేదాన్ని నేర్చుకుంటూ ఆర్య సమాజకులు, ఆర్యులు ముఖ్యంగా చేయవలసినటువంటి పని ఇదే. వేదాన్ని అర్థం చేసుకోవడం, స్వాధ్యాయం చేయడము, మనలో ఉన్నటువంటి అజ్ఞానాన్ని దూరం చేసుకొని మిగతా వారికి అటువంటి జ్ఞానాన్ని వారిని పంచి పెట్టాలి. వారి లోపల కూడా భ్రాంతులు, సందేహాలు, వాటి యొక్క నివృత్తి జరుగుతుంది. వారు కూడా సుఖంగా, సంతోషంగా, ఆనందంగా జీవించడానికి ఆస్కారం ఉంటుంది. ఈ విధంగా వయం సర్వే ఏవమేవ ప్రయత్నం కుర్మః. అద్యతనస్య వేదః చక్షు సనాతనం అస్య ప్రవచనస్య భవంతః సర్వే శ్రద్ధాపూర్వకేన శ్రవణం కృతవంతః.
एवमेव प्रयत्नं कुर्वन्तु। श्रद्धा आसक्तिपूर्वकेन संस्कृत पठनार्थम् अभ्यासार्थं वयं भवन्तः सर्वे प्रयत्नं कुर्वन्तु इति मम आशा अस्ति। ओम शं शुभं भूयात्। स्वस्तिर्भवतु।